अथ 45 सर्गः। आर्तस्वरम् तु तम् भर्तुर्विज्ञाय सदृशम् वने उवाच लक्ष्मणम् सीता गच्छ जानीहि राघवम् न हि मे जीवितम् स्थाने हृदयम् वावतिष्ठते क्रोशतः परमार्तस्य श्रुतः शब्दो मया वृषम् आक्रन्दमानम् तु वने भ्रातरम् त्रातुमर्हसि तम् क्षिप्रमभिधावत्वम् भ्रातरम् शरणैषिणम् रक्षसाम् वशमापन्नम् सिंहानामिव गोवृषम् न जगाम तथोक्तस्तु भ्रातुराज्ञाय शासनम् तमुवाच ततस्तत्र क्षुभिता जनकात्मजा सौमित्रे मित्ररूपेण भ्रातुस्त्वमसि शत्रुवत् यस्त्वमस्यामवस्थायाम् भ्रातरम् नाभिपद्यसे इच्छसि त्वम् विनश्यन्तम् रामम् लक्ष्मणमत्कृते लोभात्तमत्कृते नूनम् नानुगच्छसि राघवम् व्यसनम् ते प्रियम् मन्ये स्नेहो भ्रातरिनास्ति ते तेन तिष्ठसि विस्रब्धम् तमपश्यन्महाद्युतिम् किम् हि संशयमापन्ने तस्मिन्निह मया भवेत् कर्तव्यमिह तिष्ठन्त्या यत्प्रधानस्त्वमागतः एवम् ब्रुवाणाम् वैदेहीम् बाष्पशोकसमन्विताम् अब्रवील्लक्ष्मणस्त्रस्ताम् सीताम् मृगवधूमिव पन्नगासुरगन्धर्वदेवदानवराक्षसैः अशक्यस्तव वैदेहि भर्ता जेतुम् न संशयः देवि देवमनुष्येषु गन्धर्वेषु पतत्रिषु राक्षसेषु पिशाचेषु किन्नरेषु मृगेषु च दानवेषु च घोरेषु न स विद्येत शोभने यो रामम् प्रति युध्येत समरे वासवोपमम् अवध्यः समरे रामो नैवम् त्वम् वक्तुमर्हसि न त्वामस्मिन् वने हातुमुत्सहे राघवम् विना अनिवार्यम् बलम् तस्य बलैर्बलवतामपि त्रिभिर्लोकैः समुदितैः सेश्वरैः सामरैरपि हृदयम् निर्वृतम् तेऽस्तु सन्तापस्त्यज्यताम् तव आगमिष्यति ते भर्ता शीघ्रम् हत्वा मृगोत्तमम् न स तस्य स्वरो व्यक्तम् न कश्चिदपि दैवतः गन्धर्वनगरप्रख्यामाया तस्य च रक्षसः व्यासभूतासि वैदेहिन्यस्ता मयि महात्मना रामेण त्वम् वरारोहेण त्वाम् त्यक्तुमिहोत्सहे कृतवैराश्च कल्याणि वयमेतैर्निशाचरैः खरस्य निधने देवि जनस्थानवधम् प्रति राक्षसा विविधा वाचो व्याहरन्ति महावने हिंसा विहारा वैदेहि न चिन्तयितुमर्हसि लक्ष्मणेनैव मुक्ता तु क्रुद्धा संरक्तलोचना अब्रवीत् परुषम् वाक्यम् लक्ष्मणम् सत्यवादिनम् अनार्या करुणारम्भ नृशंसकुलपांसना अहम् तव प्रियम् मन्ये रामस्य व्यसनम् महत् रामस्य व्यसनम् दृष्ट्वा तेनैतानि प्रभाषसे नैव चित्रम् सपत्नेषु पापम् लक्ष्मण यद्भवेत् त्वद्विधेषु नृशंसेषु नित्यम् प्रच्छन्नचारिषु सुदुष्टस्त्वम् वने राममेकमेकोऽनुगच्छसि मम हेतोः प्रतिच्छन्नः प्रयुक्तो भरतेन वा तन्न सिद्ध्यति सौमित्रे तवापि भरतस्य वा कथमिन्दीवरश्यामम् रामम् पद्मनिभेक्षणम् उपसंश्रित्य भर्तारम् कामयेयम् पृथग्जनम् समक्षम् तव सौमित्रे प्राणाम् त्यक्ष्याम्यसंशयम् रामम् विना क्षणमपि नैव जीवामि भूतले इत्युक्तः परुषम् वाक्यम् सीतया रोमहर्षणम् अब्रवील्लक्ष्मणः सीताम् प्राञ्जलिः स जितेन्द्रियः उत्तरम् नोत्सहे वक्तुम् दैवतम् भवति मम वाक्यमप्रतिरूपम् तु न चित्रम् स्त्रीषु मैथिली स्वभावस्त्वेष नारीणामेषु लोकेषु दृश्यते विमुक्तधर्माश्च पलास्तीक्ष्णा भेदकरा स्त्रियः न सहेहीदृशम् वाक्यम् वैदेहि जनकात्मजे श्रोत्रयोर्भयोर्मध्ये तप्तनारा च सन्निभम् उपशृण्वन्तु मे सर्वे साक्षिणो हि वनेचराः न्यायवादी यथा वाक्यमुक्तोऽहम् परुषम् त्वया
धिक्त्वामद्य विनश्यन्तीम् यन्मामेवम् विशङ्कसे स्त्रीत्वा दुष्टः स्वभावेन गुरुवाक्ये व्यवस्थितम् गच्छामि यत्र काकुत्स्थः स्वस्ति तेऽस्तु वरानने रक्षन्तु त्वाम् विशालाक्ष समग्रावनदेवताः निमित्तानि हि घोराणि यानि प्रादुर्भवन्ति मे अपि त्वाम् सह रामेण पश्येयम् पुनरागतः लक्ष्मणेनैव मुक्ता तु रुदती जनकात्मजा प्रत्युवाच ततो वाक्यम् तीव्रबाष्पपरिप्लुता गोदावरीम् प्रवेक्ष्यामि हीना रामेण लक्ष्मणा आबन्धिष्येऽथ वात्यक्ष्ये विषमे देहमात्मनः पिबामि वा विषम् तीक्ष्णम् प्रवेक्ष्यामि हुताशनम् न त्वहम् राघवादन्यम् कदापि पुरुषम् स्पृशे इति लक्ष्मणमाश्रुत्य सीता शोकसमन्विता पाणिभ्याम् रुदती दुःखादुदरम् प्रजघानः तामात्तरूपाम् विमना रुदन्तीम् सौमित्रिरालोक्य विशालनेत्राम् आश्वासयामास न चैव भर्तुस्तम् भ्रातरम् किञ्चिदुवाच सीता ततस्तु सीतामभिवाद्य लक्ष्मणः कृताञ्जलिः किञ्चिदभिप्रणम्य अवेक्षमाणो बहुशः समैथिलीम् जगाम रामस्य समीपमात्मवान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 45 सर्गः।